ఏలూరు జిల్లా ద్వారకా తిరుమల మండలం ఐఎన్ జగన్నాథపురానికి ఏపీ డిప్యూటీ సీఎం పవన్ కళ్యాణ్ చేరుకున్నారు. అక్కడ శ్రీ లక్ష్మీ నరసింహస్వామిని దర్శించుకుని ప్రత్యేక పూజలు చేయనున్నారు. ఇప్పుడు లైవ్ చూద్దాం. శాండీ సైడ్ अस्मिन् वर्तमानस्य महार्गजान्द्रमानेन श्री विश्वावसनाम संवत्सरे दक्षिणायने हिमवन्तऋतौ मार्गशिरमासे शुक्लपक्षे चतुर्भ्याम् इन्दुवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुण विशेषणविशिष्टायाम् शुभदिनौ अस्य देवदेवस्य भगवतो नारायणस्य अखिलाण्डकोटि ब्रह्माण्डनायकस्य आदिमध्यान्तरहितस्य श्रियःपतेः काश्यपदगोत्रोद्भवस्य श्री कनकवल्ली सहित लक्ष्मी नृसिंहस्वामिनः देवता प्रीत्यर्थो अस्य यजमानस्य जनकुलगोत्रोद्भवस्य उत्तराषाढा नक्षत्रजातस्य मकरराशे जातस्य पवन कल्याण नामधेयस्य धर्मपत्नी समेतस्य सह कुटुम्बस्य बान्धवस्य क्षेमस्थैर्यधैर्य विजयाभयाजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थो सर्वेषां भक्तजनानां क्षेमस्थैर्यधैर्य विजयाभयाजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थो श्री कनकवल्ली सहित लक्ष्मी नृसिंहस्वामिनः देवता प्रीत्यर्थो सम्भवद्भिर्द्रव्यैः सम्भवद्भिर्पपचारैः सम्भावितानियमेन यथाशक्ति पुष्पार्चनं करिष्ये। ध्यानम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नृसिंहम् भीषणम् भद्रम् मृत्युमृत्युम् नमाम्यहम् वज्रनखाय विद्महे देशदृष्टाय धीमहि तन्नो नरसिंहः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्री कनकवल्ली सहित लक्ष्मी नृसिंहस्वामी देवताभ्यो नमः। ध्यानं समर्पयामि। सहस्रवीरुषा पुरुषः सहस्राक्ष सहस्रपाद सहोमिम् विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् आवाहनं समर्पयामि। पुरुष एवेदकम् सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्तस्येषाणः यदन्नेनातिरोहति आसनं समर्पयामि। एतावानस्य महिमा अदोच्चायागुष्टपूरुषः विश्वभूतानि त्रिपादस्यामृतम् दिवि पादयोः पाद्यम् समर्पयामि। त्रिपादोर्भवते पुरुषः पादो स्नेहा भवात् पुनः ततो विश्वम् जक्रामतु शासनानशने अभि हस्तयोः अर्घ्यम् समर्पयामि। तस्मात् विराटरायत विराजोऽधिपुरुषः स जातोऽत्यरिक्षत पश्चाद्भो विमथो परः मुखे आचमनीयम् समर्पयामि। यत्पुरुषेण हविषा देवा यज्ञवसन्मता वसन्तोऽस्यासीराज्यम् ग्रीष्मयध्मः शरद्धभिः शुद्धोदकस्नानम् समर्पयामि। सप्ताक्षरसन्परिधयः सप्तसमिधः कृताः देवाय यज्ञम् सन्मानाः